दे महासि पत्सूर्यस्रवसा महासि सत्रादे महासि मुन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्तैव सूर्यं विश्वेदिन्द्रस्य भक्षता वसो निजाते जन्मान ओजसा प्रतिभागं नदीम् आद्या देवा उदिता सूर्यसनिरगुंहसः पिबृतानि मुदात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रसा वर्तमानो निविशन्नमृतमर्तं च हिरण्येन सवितारथेन देवजातिभुवनानि पश्यन् ॐ भुवं स्वारिः ॐ नमस्ते रुद्रमन्यभूतो तैखवे नमः वाभ्यामुदते नमः जाते रुद्रशिवतनुरघोरा वावकासनिदयानस्तनमासन्दमया गिरिशन्दाभिजागसीः जामिखुङ्गिरिशन्दहस्ते विहस्तवे शिवाङ्कृतताङ्गुरुमाहि पुंशीः पुरुषं जगतो शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमे जगदक्ष्मगुं सुमनः सदा अदद्यो च दधिवक्ता प्रथमो दैव्योऽभिगगा अहिंस सर्वाञ्जं हयन्त